श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। अथ श्रीभैरवीकवचम् त्रैलोक्यविजयम्। ॐ श्रीदेव्युवाच। भैरव्याः सकलाविद्याः श्रुताश्चाधिगता मया। साम्प्रतं श्रोतुमिच्छामि कवचं यत्पुरोदितं। त्रैलोक्यविजयं नाम शस्त्रास्त्रविनिवारणम्। त्वत्तः परतरो नाथः कः कृपां कर्तुमर्हति। ईश्वर उवाच। शृणु पार्वति वक्ष्यामि सुन्दरि प्राणवल्लभे। त्रैलोक्यविजयं नाम शस्त्रास्त्रविनिवारकम्। पठित्वा धारयित्वेदं त्रैलोक्यविजयी भवेत्। जघान सकलान् दैत्यान् यद्धृत्वा मधुसूदनः। ब्रह्मा सृष्टिं वितनुते यद्धृत्वा भीष्टदायकम्। धनाधिपः कुबेरोऽपि वासवस्त्रिदशेश्वरः। यस्य प्रसादादीशोऽहं त्रैलोक्यविजयी विभुः। न देयं परशिष्येभ्यो साधकेभ्यः कदाचन। पुत्रेभ्यः किमथान्येभ्यो दद्याञ्छेन्मृत्युमाप्नुयात्। ऋषिस्तु कवचस्यास्य दक्षिणामूर्तिरेव च। विराट् छन्दो जगद्धात्री देवता बालभैरवी। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। अधरो बिन्दुमानाद्यः कामः शक्तिशशीयुतः। भृगुर्मनुस्वरयुतः सर्गो बीजत्रयात्मकः। बालैषामे शिरः पातु बिन्दुनादयुतापि सा। भालं पातु कुमारीशा सर्गहीना कुमारिका। दृशौ पातु च वाग्बीजं कर्णयुग्मं सदावतु। कामबीजं सदा पातु घ्राणयुग्मं परावतु। सरस्वती प्रदा बाला जिह्वां पातु शुचिप्रभा। हस्त्रैं कण्ठं हसकलरीं स्कन्धौ पातु हस्रौ भुजौ। पञ्चमी भैरवी पातु करौ हसैं सदावतु। हृदयं हसकलीं वक्षः पातु हसौः स्तनौ मम। पातु सा भैरवी देवी चैतन्यरूपिणी मम। अस्त्रैं पातु सदा पार्श्वयुग्मं हसकलरीं सदा। कुक्षिं पातु हसौर्मध्ये भैरवी भुवि दुर्लभा। ऐं ईं ॐ वं मध्यदेशं बीजविद्या सदावतु। अस्त्रैं पृष्ठं सदा पातु नाभिं हसकलहरीं सदा। पातु हसौं करौ पातु षट्कूटा भैरवी मम। सहस्त्रैं शक्थिनी पातु सहसकलरीं सदावतु। गुह्यदेशं हस्रौं पातु जानुनी भैरवी मम। सम्पत्प्रदा सदा पातु हैं जङ्घे हसक्लीं पदौ। पातु हंसौः सर्वदेहं भैरवी सर्वदावतु। हसैं ममावतु प्राच्यां हरक्लीं पावकेवतु। हसौ मे दक्षिणे पातु भैरवी चक्रसंस्थिता। ह्रीं क्लीं लिवें मां सदा पातु निरृत्यां चक्रभैरवी। क्रीं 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 पातु वायव्ये। हुं हुं पातु सदोत्तरे। ह्रीं ह्रीं पातु सदैशान्ये। दक्षिणे कालिकावतु। ऊर्ध्वं प्रागुक्तबीजानि
रक्षन्तु मामधस्थले दिक्वदिक्षु स्वाहा पातु कालिका खड्गधारिणी ॐ ह्रीं स्त्रीं हुं फट् सा तारा सर्वत्र मां सदावतु संग्रामे कानने दुर्गे तोये तरङ्गदुस्तरे खड्गकर्त्रिधरा सोग्रा सदा मां परिरक्षतु इति ते कथितं देवी सारात् सारतरं महतु त्रैलोक्यविजयं नाम कवचं परमाद्भुतं यः पठेत् प्रयतो भूत्वा पूजायाः फलमाप्नुयात् स्पर्धामूद्धूय भवने लक्ष्मीर्वाणी वसेत्ततः यशत्रुभीतो रणकातरो वा भीतो वने वा सलिलालये वा वादे सभायां प्रतिवादिनो वा रक्षः प्रकोपात् ग्रहसकुलाद्वा प्रचण्डदण्डाक्षमनाच्च भीतो गुरोः प्रकोपादपि कृच्छ्रसाध्यात् अभ्यर्च्य देवीं प्रपठेत् त्रिसन्ध्यं सस्यान्महेशप्रतिमोजयी च त्रैलोक्यविजयं नाम कवचन् मन्मुखोदितं विलिख्य भूर्च गुटिकां स्वर्णस्थां धारयेद्यदि कण्ठे वा दक्षिणे बाहौ त्रैलोक्यविजयी भवेत् तद्गात्रं प्राप्य शस्त्राणि भवन्ति कुसुमानि च लक्ष्मीः सरस्वती तस्य निवसेत् भवने मुखे एतत् कवचमज्ञात्वा यो जपेत् भैरवीं परां बालां वा प्रजपेत् विद्वान् दरिद्रो मृत्युमाप्नुयात् इति श्रीरुद्रयामले देवीश्वरसंवादे त्रैलोक्यविजयं नाम भैरवे कवचं समाप्तं। सर्वे जनाः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ओं नमः शिवाय।